महालक्ष्मी कवचम् ॐ महालक्ष्मी नमः ॐ महालक्ष्मी नमः ॐ महालक्ष्मी नमः शिरो मे विष्णुपत्नी च ललाडमममृतोद्भवा चक्षुषी श्रवणे सागराम्बुजा घ्राणं पादु वरारोहा जिह्वा मां नायरूपिणी मुखं पादु महालक्ष्मी कण्ठं वैकुण्ठवासिनी स्कन्दौ मे जानकी पादु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पादु हरौ हरिवराङ्गना वक्षपादुज श्रीदे हृदयं हरिसुन्दरीं च वैष्णवी नाडीं च पादु वाराही सखिनी देवदेवता ऊरु नारायणी पादु जानुनी चन्द्रसोदरी इन्दिरा पादुजं घे पादौ भक्त नमस्कृता नखान् तेजस्विनी पादु सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रिया ये पठन्ति महात्मानस् ते धन्या जगत्रये कवचेनावृदां गणां जनानां जयदा सदा मा देव सर्वसुखदा भव त्वममरेश्वरी भूयसिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयम् लक्ष्मीर्हरिप्रिया पद्मा एदन्नामत्रयं स्मरन् नामत्रयमिदं जिप्त्वा स याति परमां श्रियं यः पठेद् सा च धर्मात्मा सर्वान् कामान्वाप्नुयात् शिरो मे विष्णुपत्नी च ललाडममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पादु वरारोहा जिह्वा मुखं पादु महालक्ष्मी कण्ठं वैकुण्ठवासिनी स्कन्दौ मे जानकी पादु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पादु करौ हरिवराङ्गना वक्षपादुज श्रीदेवि हृदयं हरिसुन्दरी कुक्षीं च वैष्णवी पादु नाभीं पुवनमादृका पादु वाराही सखिनी देवदेवता ऊरुनारायणी पादु जानुनीचन्द्रसोदरी इन्दिरा पादुजं घेमे पादौ भक्त नमस्कृता नखान् तेजस्विनी पादु सर्वाङ्गं करुणामयी ब्रह्मणा लोकरेक्षार्थं निर्मितं कवचं श्रिया ये पठन्ति महात्मानस्ते चा धन्या जगत्रये कवचेनावृदां गणां जनानां जयदा सदा मा देव सर्वसुखदा भव भूयसिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एदन्नामत्रयं स्मरन् नामत्रयमिदं जिप्त्वा स यादि परमां श्रियं यः पठेद् सा च धर्मात्मा सर्वान् िरो मे विष्णुपत्नी च ललाडममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पादु वरारोहा जिह्वा मां नायरूपिणी मुखं पादु महालक्ष्मी कण्ठं वैकुण्ठवासिनी स्कन्दौ मे जानकी पादु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पादु करौ हरिवराङ्गना वक्षपादुज श्रीदेवी हृदयं हरिसुन्दरी कुक्षीं च वैष्णवी पादु नाभीं भुवनमादृका कडीं च पादु वाराही सत्थिनी देवदेवता ऊरुनारायणी पादु जानुनी चन्द्रसोदरी इन्दिरा पादु घेमे पादौ भक्त नमस्कृता नखान् तेजस्विनी पादु सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मिदं कवचं श्रिया ये पठन्ति महात्मानस्ते चा धन्या जगत्रये कवचेनावृतां गणां जनानां जयदा सदा मा देव सर्वसुखदा भव भूयसिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एदन्नामत्रयं स्मरन् नामत्रयमिदं जिप्त्वा स यादि परमां श्रियं यः पठेद् सा च धर्मात्मा सर्वान् कामान्वाप्नुयात्